राजश्री सोल से सारी अपडेट्स पाने के लिए बेल आइकन दबाइए। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमां आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां गोपाल did not throw stones at a tree. हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। तो नीचे એને પ્રશ્નાર્થ વાક્ય બનાવવાનું છે અને પ્રશ્નાર્થ વાક્ય બનાવ્યું છે કે did Gopal throw stones at trees. એનું ગુજરાતી શું થાય? શું ગોપાલ